अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संसदि संजाते बलात् आघात प्रकरणारोपे कांग्रेस नेतुः राहुल गान्धेः विरोधे प्राथमिकी पञ्जीकृता। भाजपा दलस्य व्रणितं सांसदद्वयं साम्प्रतमपि चिकित्सालये उपचर्यमाणम्। संसदः शीतकालीन सत्रस्य अन्तिमे दिने अद्यापि कोलाहलः आशंक्यते। कस्मिंश्चिदपि प्रवेशद्वारे सांसदानां प्रदर्शने प्रतिरोधः प्रवर्तितः। तावत् लोकसभायाः अध्यक्षः प्रकाशितवान् आदेशम्। जीएसटी दि काउन्सिल् परिषदः 55तमम् उपवेशनम् अद्य प्रभृति जैसलमेर स्थले समारभते। वित्तमन्त्रिपदासीना निर्मला सीतारमणः, राज्यानां वित्तमन्त्रिणः अथ सम्बद्धाः प्रमुखाः अधिकारिणः अपि सम्मिलिताः भवेयुः सम्मेलने। अद्य सम्भल विशेष नमाज इति प्रार्थनायाः अनन्तरं प्रारब्धं स्यात् प्राचीनमन्दिरस्य अथ वापेः पुरातात्विकं सर्वेक्षणम्। सुरक्षायाः सुदृढाः तत्र प्रबन्धाः प्रकल्पिताः सन्ति। विदेशवार्तायां नाइजीरिया देशस्य इबादान स्थले क्रिसमस फनफेयर प्रोग्राम इति कार्यक्रमावधौ दुर्घटना। 35 बालानां दुःखदा मृत्युः। आयोजकान् समेत्य अनेके निगडिताः जाताः। इदानीं वार्ताः विस्तरेण। लोकसभायाम् अद्य विधिमन्त्री अर्जुन राम मेघवालः ऐषमः 29-तमं संविधान संशोधन विधेयकम् अथ संघराज्य क्षेत्र विधि संशोधन विधेयकम् इति द्वयमपि संयुक्त समिति समक्षं प्रेषयेत्। विधेयकद्वये संघटितायां संयुक्त समित्यां लोकसभायाः 27 सदस्याः अथ राज्यसभायाः 12 सदस्याः सम्मिलिताः भविष्यन्ति। तत्रैव लोकसभायां गृहमन्त्री अमितशाहः ऐषमः त्रिभुवन सहकारी यूनिवर्सिटी इति विधेयकम् उपस्थापयेत्। एतस्मिन् विधेयके आनंद इति ग्रामीण प्रबन्धन संस्थानं विश्वविद्यालयत्वेन स्थापयेत् इति प्रस्तावः अस्ति। एतेन सममेव लोकसभायां गोवा विधानसभा निर्वाचन क्षेत्रेषु अनुसूचित जनजातीनां प्रतिनिधित्व सम्बद्धं विधेयकं, तेल क्षेत्र विनियमन विकास संशोधन विधेयकं समेत्य अन्यानि विधेयकानि विचारार्थम् अभ्युपगमनार्थं च उपस्थापितानि भवेयुः। तावत् राज्यसभायां बैंक सम्बद्धं विधि संशोधन विधेयकं विचारार्थं प्रस्तोतुं स्यात्। एतेन सममेव विनियोग संशोधनम्, आपदा प्रबन्धन संशोधन विधेयकं, रेल संशोधन विधेयकं च अवलम्ब्य चर्चार्थम् अथ प्रत्यावर्तनार्थं प्रस्तुतं स्यात्। एतदतिरिच्य सांसदाः विभिन्न संकल्पान् चर्चायै उपस्थापयेयुः। ऑल इंडिया SC/ST एसोसिएशन इति संघटनेन भारतीय रेल विभागेन बाबा साहेब वर्यस्य 75तमीं वर्षपूर्तिम् अवलम्ब्य संसदि जायमाने गतिरोधे चिंता प्रकटिता अस्ति। संघटनानुसारं वर्तमान मोदी प्रशासनेन बाबा साहेब वर्यस्य सम्माने यानि अपि कार्याणि कृतानि सन्ति तानि सर्वाणि अपि इतिहासे पञ्जीकृतानि सन्ति। सममेव संघटनेन एतदपि कथितं यत् विपक्षेण गृहमन्त्रिणः वक्तव्ये राजनीतिः कृता। मेरा ऐसा मानना है कि जहाँ तक बाबा साहब डॉक्टर भीमराव अंबेडकर जी की बात है, उनके आत्मसम्मान को कोई ठेस पहुंचती है तो हम सब लोगों को दर्द होता है। लेकिन यहाँ ये समझने की बात है कि जो हमारे देश के प्रधानमंत्री हैं माननीय श्री नरेंद्र मोदी जी, उन्होंने स्वयं ये बात कही है कि यदि बाबा साहब डॉक्टर भीमराव अंबेडकर नहीं होते तो मैं इस देश का प्रधानमंत्री नहीं बन पाता। तो मेरा ऐसा मानना है कि जो बयानबाजी हुई है उसको लेकर के और हमको ज़्यादा उत्तेजित नहीं होना चाहिए, बल्कि इस परिप्रेक्ष्य को समझने की आवश्यकता है और पूरे वीडियो को हमको देखना चाहिए। संसदः परिसरे गतदिने आचरितं मुष्टामुष्टि प्रकरणम् आलक्ष्य दिल्ल्यारक्षिबलेन राहुल गान्धेः विरोधे प्राथमिकी पञ्जीकृता अस्ति।
भाजपादलस्य आरोपः अस्ति यत् राहुलगान्धी द्वारा कृते बलात् आघाते तदीयदलस्य सांसदौ व्रणितौ जातौ। उभौ अपि तौ RML इति चिकित्सालये प्रवेशितौ स्तः। GST इति कौन्सिल् परिषदः 55तमम् उपवेशनम् अद्य प्रभृति जैसलमेर स्थले समारभते। एतस्मिन् उपवेशने वित्तमन्त्रिपदासीना निर्मला सीतारमणः, राज्यानां वित्तमन्त्रिणः अथ सम्बद्धाः प्रमुखाः अधिकारिणः अपि सम्मिलिताः भवेयुः। केन्द्रीयः गृहसहकारिता मन्त्री अमितशाहः गतदिने नवदिल्ल्यां जम्मूकश्मीरस्य सुरक्षास्थितिं समीक्षितुं समाचरितस्य उच्चस्तरीयोपवेशनस्य अध्यक्षतां कृतवान्। उपवेशनं सम्बोधयन् केन्द्रीयः गृहमन्त्री उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदी इत्येतस्य नेतृत्वे सञ्चाल्यमानम् आतङ्कवादविरुद्धं शून्यसहनशक्तीति नीतेः अन्तर्गतं वयं शीघ्रमेव आतङ्कमुक्तस्य जम्मूकश्मीरस्य लक्ष्यं प्राप्स्यामः। एतदर्थं सकलानि संसाधनानि अपि प्रापयिष्यामः। असौ एतदपि कथितवान् यत् मोदी प्रशासनं समेषां सुरक्षाबलानां प्रयासपुरस्सरं जम्मूकश्मीरे आतङ्कवादस्य उन्मूलनार्थं प्रतिबद्धम् अस्ति। अमितशाह कथितवान् यत् विधानसभा लोकसभा निर्वाचने च जम्मूकश्मीरवासिभिः कृता अभूतपूर्वसहभागिता तेषां देशस्य लोकतन्त्रे पूर्णं विश्वासं प्रकटयति। उपवेशने जम्मूकश्मीरस्य उपराज्यपालं केन्द्रीयगृहसचिवं सेनाप्रमुखं च समेत्य अनेके केन्द्रीयारक्षिबलानां प्रमुखाः अथ उच्चाधिकारिणः सम्मिलिताः आसन्। केन्द्रीयस्वास्थ्य राज्यमन्त्रिपदासीना अनुप्रिया पटेलः उक्तवती यत् भारतं मेड्टेक् सेक्टर् इति क्षेत्रे आत्मनिर्भरं जायमानमस्ति। अथ एतस्मिन् क्षेत्रे नैव आयातम् अपि तु अधुना निर्यातं करोति। असौ 21तमं CII इति स्वास्थ्यसम्मेलनं सम्बोधयति स्म। अनुप्रिया पटेलः एतदपि कथितवती यत् भारतम् एशियाक्षेत्रे चतुर्थं सर्वाधिकं बृहत्तमं चिकित्सोपकरणपरम् आपणम् अस्ति, यद्धि जापान्, चीन्, दक्षिणकोरिया देशानाम् अनन्तरं परिगणितं भवति। अवधेयं यत् एतस्मिन् सम्मेलने जगतः विशेषज्ञाः अथ कार्यकारी प्रमुखाः सहभागितां समाचरन्ति। Government of India, under the leadership of Prime Minister Narendra Modi ji, stands committed to the growth of the medical devices sector. We have been taking several initiatives from time to time, including our regulatory reforms and programs and schemes like PLI or the Medical Devices Park, or the new scheme that has come up for the strengthening of this industry, the PRIP scheme, the MedTech Mitra. These are very important initiatives which have been taken by the government and our department to ensure that we give the much desired boost in the fillip to this industry. अद्य उत्तरप्रदेशस्य संभल स्थले जुम्मा विशेष नमाज इति प्रार्थनायाः अनन्तरं तत्र स्थितस्य प्राचीन शिवमन्दिरस्य अथ वापेः भारतीयं पुरातात्विकं सर्वेक्षणं प्रारब्धं स्यात्। एतदर्थं तत्र स्थले सुरक्षायाः सुदृढाः प्रबन्धाः प्रकल्पिताः सन्ति। तावत् महाकुम्भवार्ता। उत्तरप्रदेशस्य प्रयागराज स्थले पवित्र महाकुम्भस्य आयोजनम् उद्दिश्य सजवं सज्जताः समाचर्यमाणाः सन्ति। महाकुम्भे अत्र देशविदेशतः समागमिष्यमाणेभ्यः श्रद्धालुभ्यः सुगमयात्रां प्रापयितुं रेलविभागेन 34 विशिष्टरेलयानानां घोषणा कृता अस्ति। एतानि विशिष्टरेलयानानि मुम्बै, पुणे, नागपुरनगरं च समेत्य अन्येभ्यः विभिन्ननगरेभ्यः सञ्चालयिष्यन्ते। एतदतिरिच्य काशी विश्वनाथ, चित्रकूट, विन्ध्याचल, अयोध्या दर्शनार्थं च आगमिष्यमाणेभ्यः श्रद्धालुभ्यः रिंग रेल कनेक्टिविटी इति विशिष्टसुविधा प्रदास्यते। उत्तरमध्य रेलभागस्य मुख्यः जनसम्पर्काधिकारी शशिकान्त त्रिपाठी इत्येषः उक्तवान् यत् रेलविभागः आधुनिकीकरणदिशि आवश्यकान् पदक्रमान् उत्थापयति। देशविदेशतः आगच्छन्तः श्रद्धालवः नैव केवलं सङ्गमस्य प्रत्युत अन्यधर्मस्थलानाम् अपि दर्शनं कुर्वन्तु, तदर्थं रेलविभागेन प्रयत्नः विधीयते। अवधेयं यत् कुम्भमेला सम्बद्धेषु विशिष्टरेलयानेषु आरक्षणसुविधा अद्य प्रभृति सर्वेषु अपि PRS इति केन्द्रेषु अथ वेबपटलेषु समारब्धा भवेत्। बहुत सारे यात्री ऐसे हैं जो न केवल प्रयागराज संगम में बल्कि यहाँ के जो आसपास के तीर्थ स्थान हैं, जैसे अयोध्या धाम है, काशी विश्वनाथ हैं,
विंध्याचल में देवी जी का विंध्यवासिनी का मंदिर है, चित्रकूट है, यहाँ भी यात्रा करना चाहते हैं। इसके लिए हम लोगों ने बहुत सारी रिंग रेल सर्विस चलाएंगे जो पूरे कुंभ पीरियड के दौरान चलेंगी। कुछ विशेष यात्री वर्ग होता है जो इन पर्टिकुलर तीर्थ स्थानों के दर्शन करना चाहता है, उसको भी हर समय सहूलियत के साथ ट्रेन मिल जाएगी। इस उद्देश्य को ध्यान में रखते हुए रिंग रेल सर्विस चलाई जाएगी। नाइजीरिया देशस्य इबादान स्थले गतदिने समायोजिते क्रिसमस फनफेयर प्रोग्राम इति कार्यक्रमावधौ एका दुर्घटना सञ्जाता यत्र 35 बालानां दुःखदा मृत्युः अभवत्। प्रकरणे आयोजकान् समेत्य अनेके जनाः आरक्षिबलेन निगडिताः सन्ति। तावत् राष्ट्रपतिः बोला टिनुबू इत्येषः पीडितपरिवारान् प्रति संवेदनाम् अभिव्यक्तवान् अथ दुर्घटनायाः अन्वीक्षणादेशं च असौ प्रकाशितवान्। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।